सन्नो भवत्पर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि हृदं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम्। ॐ शान्ति शान्ति शान्तिः। श्रीक्षाम्याश्यामः वर्णस्वरः आत्राबलं सामसन्धानः इत्युक्तश्रीक्षा सगनौ यतः सगनौ ब्रह्मवक्षसं अदारसहुङ्गिताय उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्यौतिषमधिविद्यमधिप्रजमध्यात्मम् कामकासंहिता इत्यासक्ष्यते अदातिलोकं पृथिवीपूर्वरूपं द्यौरुत्तररूपम् आकाशस्सन्धिः वायुस्सन्धानम् इत्यधिलोकम् अदादिज्यौतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्धानम् इत्यदिज्यौतिषम् अदादिविद्यम् आचार्यपूर्वरूपम् अन्देवायुत्तररूपम् विद्यासन्धिः प्रवचनम् सन्धानम् विद्यधिविद्यम् अदादिप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननम् सन्धानम् इत्यदिप्रजम् अताध्यात्मम् अतरागमपूर्वरूपम् उत्तरागणरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति मामहादहुङ्गिताः य एव वेदामहादहुङ्गिता व्याख्यातावेद सन्दीयते व्रजया वसुभिः ब्रह्मवर्चसेन अन्नाद्येन सुवर्गेण लोकेन यत्सन्दसा वृषभो विश्वरूपः छन्दोऽभ्योऽमृता सम्बभूव समेन्द्रो मेधया कृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विसर्शनम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणकोशोऽधि मेधया विहितः इदं मे वोपाय आवहन्ति विदन्वानः पूर्वाणासीरमात्मनः वासागुंसिममकावच्च अन्नपाने सर्वदा ततो मे प्रियमावह सोमसां वसुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशो जनेशानि स्वाहा श्रेयान्वत्सोऽसानि स्वाहा तन्भावः प्रविशानि स्वाहा समावः प्रविश स्वाहा तस्मिन् सहस्रशाखे निपकाकं द्वयमुजे स्वाहा यथा प्रवकायन्ति निरामासाहर्जनम् एवं मां ब्रह्मचारिणः दादरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमावाहि प्रमावद्यस्व ऊर्ध्ववत्सु वरिदिवा येधास्तिस्रो हृदयः तासामुखस्मैतां चतुर्थीं माहासमस्य प्रवेदयते महयिते
तद्ब्रह्म स आत्मा अंगान्यन्या देवता भूरिति वा अयं लोकः उपरित्यन्तरिक्षं सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि एवं विमहीयन्ते भूरिति वायुः भुव इति सामानि सुवरिति यजो वंसि मह इति ब्रह्म ब्रह्मणा वाव सर्वे महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नः अन्नेन वाव सर्वे प्राणा महीयन्ते आवा एताश्चतुश्चतुश्रो व्याहृतयः आयो वेद स वेद ब्रह्म सर्वेस्मै देवा बलिमा वहन्ति स एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एषस्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्धते यभूगशीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भुव इति वायो सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिः वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म प्रत्यात्मप्राणानां मन आनन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं द्यौदिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानो बाण उदानः समानः चक्षुश्रोत्रं मनो वाक्तर्मद्या एतदधिविषाय ऋषिरोचते पाङ्क्तं वा इदं सर्वं पाङ्क्तेनैव पाङ्क्तर्गशृणोतीति ओमिति ब्रह्म ओमितीदं सर्वम् ओमित्येतदनुकृत्य आप्यो श्रावयेत्या श्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति सत्राणि सगुंसन्ति ओमित्यत्पर्यर्प्रतिगृणं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन्नः ब्रह्मोपाप्नवानेति ब्रह्मैवोपाप्नोति मृतञ्च स्वाध्याय प्रवचने च सत्यञ्च स्वाध्याय प्रवचने च तपस्य स्वाध्याय प्रवचने च तपस्य स्वाध्याय प्रवचने च समस्य स्वाध्याय प्रवचने च अग्नयस्य स्वाध्याय प्रवचने च अग्निहोत्रस्य स्वाध्याय प्रवचने च अदितयस्य स्वाध्याय प्रवचने च मानुषस्य स्वाध्याय प्रवचने च प्रजास्य स्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रवचने च प्रजापतिस्य स्वाध्याय प्रवचने च सत्यमिति सत्यवसाराधीरः तवैरिकवो नित्यवो ऋषिः स्वाध्याय प्रवचने ये वेदिनागो पौद्गल्यः तद्दिनमः अहं ऋष्यक्षरेरिवः नित्यमिष्टं गिरेरिवः ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगुं समत्सदं सुमेधा अमृतोक्षितः इति कृसङ्गोर्वेदानुवचनम् एवमनोज
सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्सानि कर्माणि तानि सेवितव्यानि नौमितराणि यान्यस्माकं सुतरितानि तानि त्रयोपास्यानि नौमितराणि एके सास्मस्ते यागुंसो ब्राह्मणाः त्वया धनेन प्रस्तवितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् प्रिया देयम् मिया देयम् संविदा देयम् अदयति ते कर्म विधिचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्भर्षिणः युक्ताः अयुक्ताः अनुक्षादत्यादेशो एतत्र ब्राह्मणाः सम्भर्षिणः युक्ता आयुक्ताः अनुक्षाधर्मकामास्युः यदा तेषु वर्तेरण्य तदा तेषु वर्तेताः एषः देशः एष उपदेशः एषा वेदोपनिषत् एष संशासनम् एवमुपासितव्यम् एवमुपैतसमास्यम् सन्नो मित्रसम्मर्णः सन्नो भवत्वद्यमा सन्नो इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् उतमवादिशम्